हरिः ॐ। नमामि दूतं रामस्य सुखदं च सुरद्रमम् पीनदत्तमहाबाहुं सर्वशत्रुनिवारणम् नानारत्नसमायुक्तकुण्डलादिविराजितम् सर्वदाभीष्टदातारं सतां वै दृढमावहे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैः स्वशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् इति श्रीव्यासराजविरचितम् यन्त्रोद्धारक हनुमत्स्तोत्रम् सम्पूर्णम्।